ॐ नमःण्डिगायै अथा महिषासुरवधा ॐ श्रीमहादेवी नमः ॐ ऋषिरुवाजा निहन्यमानं तलसैन्यम् अवलोक्यमहासुरः महासुरह शिक्षुरकौ वाद्ययोधुमताम्बिकां स देवीं शरवर्षेण ववर्षसमरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य ततो देवी लीलयैव शरोत्करान् जघानतुरगान्बाणैर्यववाजिनां चिच्छेत च धनुःसद्यो ध्वजं जादिसमुदं विव्याधजैवगात्रेषु छिन्नधन्वानमाशुगैः स छिन्नधन्वा विरधो हताशो हत अभ्यतावततां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धने आजघानभुजे सव्ये देवीमप्यदिवेगवान् तस्याः खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राहशूलं स को बादरुणलोचनः शिक्षे पचततैस्तत्तु भद्रकाळ्यं महासुरः जाज्वल्यमानं तेजोभि रविबिम्बमिवाम्बरात् शिक्षे पचततस्तत्तु भद्रकाळ्यं महासुरः तेजोभि तेजोभिरिविबिम्बमिवाम्बराद् दृष्ट्वा तदावदच्छूलं देवी शूलममुञ्चत तेन तच्छदानीतं शूलं स च महासुरः हते तस्मिन् महावीर्य महिषस्य च मूपतौ चामरस्त्रिदशार्दनः सोऽभिशक्तिं मुमोजाधा देव्यास्थामम्बिकादृदं हुङ्गाराभिहदां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निबदितां दृष्ट्वा क्रोधसमन्वितः चिक्षे भजामरशूलं बाणैस्तदपि साचिन तदसिंहसमुत्पत्य गजकुम्भान्धरस्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ तदस्थौ दू तस्मान्नागान्महिं यदौ युधादेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्यजमृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टिदलैश्चैव कराळश्च निपातितः देवी क्रुद्धा भिन्दिपालेन बाणैस्ताम्रं तथान्धगम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रित्रिनेत्रायत्रिशूलेन जघानपरमेश्वरी बिडालस्यासिनागायात् पातयामास वैशिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामासतान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेभैस्तधाभरान् लाङ्गूलदाडिदांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन ना कांश्चिदभरान् नादेन भ्रमणेन ना जा निःश्वासपवनेनान्यान् पातयामासभूतले निपात्यप्रमदा निगम् अभ्यधावतथोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे दधोऽम्बिग सोऽभिः कोपान्महावीर्य कुरक्षुण्णमहीदलः शृङ्गाभ्यां पर्वतानुचां चिक्षेप च न च वेगभ्रमणनिक्षुण्णा महीतस्य व्यशीर्यता लाङ्गुलेनाहतश्चाब्धि प्लावयामास सर्वतः धृतशृङ्गविभिन्नश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्थाशदशो निपेतुर्नभसो जलाः इति क्रोधसमाध्मादम् आपदन्दं महासुरं दृष्ट्वा सा चण्डिकाकोपं तद्वधाय तदाकरोद् साक्षिप्त्वा तस्य वैपाशम् तं बबन्धमहासुरं तत्याजमाखिशं रूपं सोऽपि बद्धो महामृधे तदसिंहो भवत्सद्यो यावत्तस्याम्बिगाशिर छिनत्ति तावत्पुरुष खड्गपाणिरदृश्यत तत एवाशुपूरुषं देवी चिच्छेदसायकैः तं खड्गजर्मणा सार्धं तदशोभून्महागजः तद एवाशुपुरुषं देवि चिच्छेदसायकैः तं खड्गजर्मणा सार्धं तदसोभून्महागजः करेण ज महासिंहं तं च गर्षजगर्ज च कर्षदस्तु करं देवि खड्गेन निरकृन्ततः ततो महासुरो भूयो माहिषं वपुरस्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं तदक्रुद्धान् जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव यहासारुणलोचना ननर्दजासुरस्सोऽपि बलवीर्यमदोद्धदः विषाणाभ्यां जिक्षेवा चण्डिकां प्रतिभूधरान् सा च तान् प्रहिदांस्थेन चूर्णयन्दीशरोत्करैः उवाच तं मदोद्धूद गर्जगर्ज क्षण मूढ़ मधुयावत्म्य हम मै थयि हेत्र गर्जिष्युदेवतावाच येन्मुवा सुत्पत् सारूढ़ात महासुर पाद्याक्रम्यके शूल नैन माड़यत तदसो सो विपदक्रांद तया निज मुखा तथ अर्ध निष्क्रतवासी दीर्ण संवृत अर्ध निष्क्रांतवासौ युध्यमो महासुर तया महासिना दिव्या शिश्चि निपति सर्वम दैत्यसैन्यं ननाशदत् प्रहर्षं च परं जग्मुः सकला देवदागणाः तुष्टुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपदयो ननुर्दुश्चाप्सरोगणाः इति श्रीमार्कण्डेयपुराणे सावन्निके मन्वन्तरे